हरिः ॐ श्रीगुरुभ्यो नमः। नमः सर्वेभ्यः, सर्वेषां हार्दं स्वागतं। वयं प्रार्थनया आरभमहे। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णं परन्निर्गुणं निर्विशेषं निरीहम् परब्रह्मरूपं गणेशं भजेम। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। ज्ञानं देहि स्मृतिं देहि, विद्यां देहि सरस्वती, प्रतिष्ठां कवितां देहि, शक्तिं शिष्यप्रबोधिकाम्। वसुदेवसुतं देवं कंसचाणूरमर्दनं, देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे, नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। धन्यवादः सर्वेभ्यः। इदानीं 14 श्लोकं पश्यामः। मात्रा स्पर्शास्तु कौन्तेय, शीतोष्णसुखदुःखदाः, आगमापायिनो नित्याः, तां स्थितिक्षस्व भारत। मात्रा स्पर्शास्तु कौन्तेय, शीतोष्णसुखदुःखदाः, आगमापायिनो नित्याः, तां स्थितिक्षस्व भारत। अत्र महाप्राण, अत्र विसर्ग अस्ति, विसर्गानन्तर खकार अस्ति, अतः अत्र जिह्वामूलीय अस्ति दुःख। महाप्राणम् एवम्। अत्र इदानीं पदच्छेदं पश्यामः। मात्रा स्पर्शाः तु कौन्तेय, शीतोष्ण सुखदुःखदाः, आगमापायिनः, अनित्याः, तान् तितिक्षस्व भारत इति पदच्छेदः भवति। अन्वयम् एवं भवति। अत्र कौन्तेय कौन्तेय इति अत्र सम्बोधनम् अस्ति। मात्रा स्पर्शाः तु शीतोष्णसुखदुःखदाः, आगमापायिनः, अनित्याः, भारत तदपि सम्बोधनं। तान् तितिक्षस्व इति अन्वयं भवति। पदार्थम् एवम् अस्ति। अत्र कौन्तेय, अत्र हे कौन्तेय इत्युक्ते हे कुन्तीपुत्र इति। कौन्तेय अत्र पाण्डवाः सर्वे भवति, परन्तु अत्र कुन्तीपुत्र अत्र पार्थम् एव भवति, पार्थः एव भवति। हे कुन्तीपुत्र, मात्रा स्पर्शाः तु, अत्र विषयसंयोगाः तु इति। शीतोष्णसुखदुःखदाः, अत्र शीतम् उष्णं सुखं दुःखं ये ददाति ते इति अर्थं भवति। अनन्तरम् आगमापायिनः, अत्र संयोगविषयोगशीलाः इति भवति। अनित्याः न नित्याः इति अर्थं। भारत, हे भरतकुलोद्भवः, कुलोद्भव इति अत्र अपि सम्बोधनं। तान् तितिक्षस्व, तान् सहस्व, सर्वम् एतत् सर्वं सहस्व इति भवति। अत्र पश्यामः एतत् किम् इति। अत्र मात्रा स्पर्शाः तु इत्युक्ते मीयन्ते अनया मात्रा इति करणार्थे इति भवति। स्पर्शः इत्युक्ते अत्र संयोगः इति अर्थं भवति। अत्र मात्रा स्पर्शः इत्युक्ते इन्द्रियम् इति अयं श्लोके इति अर्थः। मात्राणां स्पर्शः इत्युक्ते इन्द्रियाणां स्पर्शः इति। अत्र संयोगः इन्द्रियाणाम् इति। शीतोष्ण सुख दुःख ये ददाति तानि इति अर्थम्।
आगमः च अपायः च आगमापायिनः अत्र आगमः च अपायः च इति आगम इत्युक्ते अत्र जननम् अपाय अपगमनं नाशः इति अर्थं भवति अत्र तद् सर्वम् अपि तितिक्षस्व सर्वमपि तान् सहस्व सहनं करोतु इति अर्थं भवति एतत् सर्वे अस्माकं जीवने भवति तत् सर्वम् अपि भवान् सहस्व सहनं करोतु इति अर्थम् अत्र मात्राणां स्पर्शः कीदृशः भवन्ति इति भवन्ति चेत् तद् शीतोष्ण दुःखानि ददाति तद् सर्वं शीतः उष्ण अपि च सुखदुःखं ददाति इति अत्र इन्द्रियस्पर्शः शीतोष्ण सुखदुःखदः भवति पुनः आगमपायी भवति तदपि भवति उद्भवति आगमपायिनः इत्युक्ते अत्र आगच्छति गच्छति अथवा उद्भवति निर्गच्छति इति तदपि वक्तुं शक्यते ते सर्वं ते अनित्याः अत्र सर्वं न तिष्ठति आगच्छति गच्छति अतः नित्याः नास्ति अनित्याः इति एव अनित्याः तस्मात् तान् सहस्व तद् सर्वम् आगच्छति गच्छति अस्माकं जीवने सुखदुःखसमभावः इति वक्तुं शक्यते खलु अत्र दुःखः आगच्छति सर्वे अत्र दुःखेन भवति वा न खलु दुःखक्षणिकमात्रः सुख अपि तदपि क्षणिकमात्रः अत्र सुखदुःख शीत उष्ण तदपि क्षणिकमात्रः तद् आगच्छति अपि च गच्छति तत् सर्वम् अत्र सहस्व सहनं करोतु सहस्व इति अत्र अर्थमस्ति अनन्तरम् अत्र नेत्रयोः दर्शनेन सुखं स्यात् अथवा दुःखं स्यात् इति अर्थः भवति अत्र अनन्तरं मात्राणां स्पर्शः शीतोष्ण दद्यात् शीतं कदाचित् सुखं भवेत् कदाचित् दुःखमपि भवेत् इति उष्णं कदाचित् सुखं भवेत् शीतं कदाचित् सुखं भवेत् शीतं दुःख सुखमपि भवितुं शक्यते इति उष्णमपि सुखं भवितुं शक्यते कदाचित् दुःखमपि भवितुं शक्यते इति अत्र इन्द्रियस्पर्शः शीतोष्णादि जनयति अनन्तरं ते तु सुखदुःखादि जनयन्ति इति अत्र भावः अस्ति पुनः एषः आगमापायी अस्ति अनित्याः ते अनित्याः अस्ति आगमापायी गच्छन्ति आगच्छति गच्छन्ति ते अनित्याः अस्ति तान् तितिक्षस्व सह्य इति अर्थः प्रथमम् एकमस्ति अत्र मात्राणाम् इन्द्रियाणां संयोगः इति अत्र अनन्तरं स्पृश्यन्ते इति स्पर्शाः इति अत्र तन्नाम विषयाः अत्र शब्दादयः स्पर्शाः अतः अत्र मात्रा स्पर्शाः च सुखदुःखदाः इति अत्र उष्णम् अपि अनियतस्वरूपम् अस्ति ग्रीष्मकाले उष्णं दुःखं जनयति तदेव वृष्णिकाले अपि तदेव उष्णं सुखम् अपि जनयति तदेव अनियतम् अस्ति तदपि आगच्छति गच्छति एतद् अनियतं नित्यं नास्ति इति अत्र सारांशः एवमस्ति अत्र सर्वे आगच्छति गच्छति सुखम् आनयति दुःखम् अपि ते अनित्याः इति तान् सर्वं भवान् सहस्व इति उपदेशं कृतवान् अस्ति अस्तु इदानीं श्लोकं पश्यामः मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तां तितिक्षस्व भारत मुरली महोदय राम राम मात्रा स्पर्शाः तु कौन्तेय शीतोष्ण सुख दुःखदाः दुःखदाः एव दुःखदाः अत्र विसर्ग अस्ति किल विसर्ग अत्र जिह्वामूल्य भवति हाफ् हा वक्तव्यं दुः इति दुःखकथाः कदाः नास्ति दुःखदाः ददाति दाः इत्युक्ते ददाति इति दुःखदाः आगमापायिनः
आगमापायिनः अनित्याः अनित्याः तान् तान् तितिक्षस्व तिदिक्षस्व भारत भारत मात्रास्पर्शास्तु मात्रास्पर्शास्तु कौन्तेय कौन्तेय शीतोष्णसुखदुःखदाः शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः आगमापायिनो नित्याः पाहि नास्ति पायि वै पायिनो हा, नित्याः हा। तां स्थितिक्षस्व तां स्थितिक्षस्व भारत भारत मात्रास्पर्शास्तु कौन्तेय मात्रास्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः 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 आगमापायिनो नित्याः आगमापायिनो नित्याः आगमापायिनो नित्याः तां स्थितिक्षस्व भारत तां स्थितिक्षस्व भारत मात्रास्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः मात्रास्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः मात्रास्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तां स्थितिक्षस्व भारत आगमापायिनो नित्याः तां स्थितिक्षस्व भारत आगमपायिनो न नित्या आगमा दीर्घ अस्ति आगमापायिनो नित्याः आगमापायिनो नित्याः तां स्थितिक्षस्व भारत आगमापायिनो नित्याः तां स्थितिक्षस्व भारत मात्रास्पर्शास्तु कौन्तेय शीतोष्णसुखदाः दुःख आगमापा दुःख दुःख शीतोष्णसुखदुःखदाः शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तां स्थितिक्षस्व भारत मात्रास्पर्शास्तु कौन्तेय सुखदुःखदाः आगमापायिनो नित्याः तां स्थितिक्षस्व भारत रेवती कल्याणरामन् भगिनी। मात्रा स्पर्शास्तु कौन्तेय सुखदुःखदाः आगमापायिनो नित्याः तां स्थितिक्षस्व भारत दीर्घ नास्ति मा तां स्थितिक्षस्व तितिक्ष तितीक्ष नास्ति तितिक्षस्व तां स्थितिक्षस्व भारत मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तां स्थितिक्षस्व भारत हरिता येल्लूरी भगिनी। मात्रा स्पर्शस्तु
स्पर्शास्तु कौन्तेय मात्रा दीर्घ मात्रा मात्रा स्पर्शास्तु मात्रा स्पर्शस्तु न कौन्तेय स्पर्शस्तु न भगिनि स्पर्शा अहम् उक्तवती किल मात्रा स्पर्शा ओके ओके मात्रा स्पर्शास्तु कौन्तेय कौ शी कौन्तेय कौन्तेय शीतोष्ण दुःखदाः आगमापायिनो नित्याः तां स्थितिक्षास्व भारत अत्र दीर्घमस्तु तां स्थितिक्षस्व भारत तां स्थितिक्षस्व भारत अत्र जिह्वामूलीय अस्ति दुः दुःख दुः इति वक्तव्यम् ओके दुःख दुःख अनन्तरम् आगच्छति अभ्यासेन आगच्छति अस्तु Yeah. कामकोटि भगिनी मात्रा स्पर्शास्तु कौन्तेय शीतोषण सुख क्षण नास्ति शीतोष्ण शीतोष्ण सुख दुःखदाः अल्पप्राण ओके सुख दुःख दुःखदाः आगमापायिनो नित्याः तां स्थितिक्ष्व भारत स्व गच्छति स्व तां स्थितिक्षस्व तां स्थितिक्ष्व भारत न क्षस्व क्षस्व तितिक्षा जानाति किल तितिक्षस्व ओके 1 सेकेंड भगिनी मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुख दुःखदाः महाप्राण नास्ति अल्पप्राण दुःखदाः आगमापायिनो नित्याः तां स्थितिक्ष्व भारत क्ष्व नास्ति भगिनि तां स्थितिक्षस्व ओके तां स्थितिक्ष्व भारत नास्ति प्राक्टिस् करोतु द्वय सौम्य चिदानंद भगिनी मात्रा स्पर्शास्तु कौन्तेय शीतोष्णा सुखदुःखदाः आगमापायिनो नित्याः तां स्थितिक्षस्व भारत एकवारं मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुखदुःखदाः अत्र शीतोष्ण पृथक् न शीतोष्ण सुख एकवारम् ओके शीतोष्ण सुखदुःखदाः वदति चेत् तत्र दीर्घ भवति किल शीतोष्ण सुख दुःखदाः शीतोष्ण सुखदुःखदाः आगमापायिनो नित्याः तां स्थितिक्षस्व भारत अग्रिमश्लोकं पश्यामः यं हि नौ व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते यं हि नौ व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते अत्र पदच्छेदं पश्यामः यं हि न व्यथयन्ति एते पुरुषं पुरुषर्षभ
सुखं धीरं सः अमृतत्वाय कल्पते इति पदच्छेदः अस्ति। अत्र अन्वयम् एवं भवति। पुरुषर्षभ, अत्र सम्बोधनम् अस्ति पुरुषर्षभ इति। एते यं समदुःखसुखं धीरं पुरुषं न व्यथयन्ति सः अमृतत्वाय कल्पते इति अर्थम्। अति सुलभमस्ति, कष्टं न। पुरुषर्षभ, अत्र हे पुरुष श्रेष्ठ, अत्र सम्बोधनम्। एते, अत्र मात्रास्पर्शाः, अत्र पूर्वतनश्लोके दृष्टवन्तः खलु मात्रास्पर्शाः इति। तद् मात्रास्पर्शः यं समदुःखसुखम्, अत्र सुखं दुःखं च समम् इति भवति, अत्र मन्यमानम् इति भवति। अनन्तरं धीरं मनस्विनं न व्यथयन्ति न पीडयन्ति सः जनः इति। अत्र अमृतत्वाय इत्युक्ते अमृतजन्यः इति भवति, अत्र मोक्षाय मुक्तये इति भवति। कल्पते योग्यः भवति इति अर्थं भवति। अत्र तात्पर्यं पश्यामः। अत्र एवमस्ति अन्वय। अत्र हे अर्जुन न चालयन्ति न पीडयन्ति, एते नाम अत्र इन्द्रियस्पर्शाः न चालयन्ति न पीडयन्ति इति समदुःखसुखं धीरं पुरुषं एते इन्द्रियस्पर्शाः न चालयन्ति इति अर्थम्। अत्र इन्द्रियस्पर्शाः संयोगाः एतं धीरं समदुःखपुरुषं न चालयन्ति व्यथयन्ति अथवा न पीडयन्ति इति अर्थम्। अत्र ते मोक्षं प्राप्नोति इति समर्थः भवति, सः मोक्षं प्राप्तुं समर्थः भवति इति अर्थम्। अत्र यः जनः सुखं दुःखं च समं मन्यते, सुख अपि च दुःखं समानम् एव मन्यते, तदपि अस्माकं जीवने सुख आगच्छति दुःखमपि आगच्छति, सुखमपि गच्छति दुःखमपि गच्छति, तत् सर्वमपि समानम् इति यः जनः मन्यते तं शीतोष्णसुखदुःखकराः विषयसम्बन्धाः किञ्चिदपि न व्यथयन्ति, अत्र न चालयन्ति न पीडयन्ति तत्सर्वम् इति। अयं द्वन्द्वं सहिष्णुः जनः मोक्षं प्राप्तुं योग्यः भवति। तत्सर्वं समः इति यः मन्यते ते अपि मोक्षं प्राप्तुम् अर्हति इति भगवन्तः उक्तवान् अत्र। अस्तु, सुलभम् अस्ति किञ्चित् तद्। अस्तु, पश्यामः। यं हि नौ व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते। अत्र द्वित्वम् अस्ति, पश्यतु। नौ व्यथ, अत्र सुखन् अनुस्वारस्य नकार परसवर्णः भवति। सुखन् अत्र दकार अस्ति, अतः परसवर्णः नकार भवति। अत्र जुहामूल्य अस्ति दुः इति वक्तव्यं, दुःखं दुःख इति। ओके। पावना धनशेखर भगिनी। राम राम। यं हि न व्यथयन्ति एते पुरुषं पुरुषर्षभ। अत्र पुरुषः ऋषभव इव इति भवति, पुरुषर्षभ इति। समदुःखसुखं धीरं सः अमृतत्वाय कल्पते। यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ
समदुःखसुखं धीरं समदुःखसुखं धीरं सोमृतत्वाय कल्पते सोमृतत्वाय कल्पते यं हि न व्यथयन्त्येते यं हि न व्यथयन्त्येते नौ नास्ति नौ व्यथा खलु यं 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 हि हि नौ न अत्र द्वित्वं भवति व्यथायन्त्य इत्युक्ते अत्र यं हि न व्यथयन्त्येते पृथक् नास्ति यं हि न व्यथयन्त्येते यं हि न व्यथयन्त्येते यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ पुरुषं पुरुषर्षभ समदुःखसुखं धीरम् समदुःखसुखं धीरम् सोमृतत्वाय कल्पते सोमृतत्वाय कल्पते यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोमृतत्वाय कल्पते समदुःखसुखं धीरं सोमृतत्वाय कल्पते समदुःखसुखं धीरं दुःख ओन्ली दुःख न दुःख समदुःखसुखं धीरं सोमृतत्वाय कल्पते फुल स्टॉप यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोमृतत्वाय कल्पते यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोमृतत्वाय कल्पते पावनी भगिनी यं हि नो व्यथयन्ते ते पुरुषं पुरुषर्षभा समदुःखसुखनौ धीरं सोमृतत्वाय कल्पते एकवारं यं हि नो व्यथयन्ते ते पुरुषं पुरुषर्षभा समदुःखसुखन धीरं सोमृत अत्र यं हि न व्यथयन्त्येते ओके अनन्तरं समदुःखसुखं धीरं सुखं नास्ति सुखन् अत्र नकार अत्र लैन् अस्ति किल सुखन् हलन्त इति वदति अत्र सुखं धीरम् इति ओके ओके भगिनि वदतु यं हि नो व्यथयन्ते ते पुरुषं पुरुषर्षभा भा मास्तु पुरुषर्षभ यं हि नो व्यथयन्ते ते पुरुषं पुरुषर्षभा समदुःखसुखं धीरं सम्यक् सोमृतत्वा नास्ति सोमृतत्वाय कल्पते एवं सम्यक् विक्की महेन्द्र महोदय यं हि न व्यथयन्ते पुरुषं यन्त्येते डबल अस्ति यन्त्येते य हि न यं यं हि न व्यथन्त्यन्ते एते
पुरुषं पुरुषशभ समदुःखसुखं धीरं कन्धीरं सुखं धीरं सोमृतवाय कल्पते न सोमृतत्वाय सोमृतत्वाय कल्पते आ, यं हि न व्यथयन्ते पुरुषं व्यथयन्त्येते स हि न न पश्यतु यं यं हि न व्यथयन्त्येते आ, पुरुषं पुरुषशभ समदुःखसुखं धीरं सोमृतत्वाय सोमृतत्वाय तत्व आ, सोमृतत्वाय सोमृतत्वाय कल्पते आ, प्रैक्टिस ओके प्राक्टिस् करोतु राजेश्वरी नंदकुमार भगिनी यं हि न व्यथयन्ते ते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोमृतत्वाय कल्पते यं हि न व्यथयन्ते ते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोमृतत्वाय कल्पते उमा पाटिल भगिनी हा यं हि न व्यथयन्ते ते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोमृतत्वाय कल्पते यं हि न व्यथयन्ते ते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोमृतत्वाय कल्पते सम्यक् धन्यवादः अग्रिमश्लोकं पश्यामः नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः अत्र पदच्छेदः एवम् अस्ति न असतः विद्यते भावः न अभावः विद्यते सतः उभयोः अपि दृष्टः अन्तः तु अनयोः तत्त्वदर्शिभिः इति पदच्छेदः अत्र अन्वयः एवमस्ति असतः भावः न विद्यते सतः अभावः न विद्यते अनयोः उभयोः सदसतोः इत्यत्र अपि अन्तः तत्त्वदर्शिभिः दृष्टः इति अत्र भवति पदार्थः एवमस्ति असतः असत् पदार्थस्य पदार्थस्य इति अत्र अर्थः भावः अस्तिता इति अर्थः अनन्तरं न विद्यते न भवति इति अत्र अनन्तरं सतः सत्पदार्थस्य अभावः अत्र अस्तिताराहित्यम् इति अस्तिताराहित्यम् इति भवति अत्र न विद्यते न भवति इति न अस्ति इति अत्र अनयोः उभयोः अत्र सदसतोः इति सद् असत् सत् असत् योः इति अर्थः भवति अपि पदार्थयोः इति अन्तः अत्र शिखरम् इति भवति निर्णयः इति तत्त्वदर्शिभिः अत्र आत्मज्ञानवद्भिः ब्रह्मविद्भिः इति भवति अत्र दृष्टः वीक्षितम् इति अत्र अस्ति पदार्थः इदं पश्यामः किम् अस्ति सारांशः इति अत्र यद् सत् इत्युक्ते अत्र सदसत् न असत् अत्र अस्ति किल सत् अत्र सद् इत्युक्ते अत्र यद् अस्ति तद् सत् यद् नास्ति तद् असत् यद् अस्ति तद् सत्
यद् नास्ति तद् असत्। अत्र व्याकरण अत्र दृष्टः अत्र अर्थः एतद् सरलः भवति। अत्र यद् अस्ति तद् सत्, यः अस्ति सः सन्, या अस्ति सा सति इति अत्र व्याकरणे प्रयोगः अस्ति। अत्र यद् अस्ति तस्य भावः नास्ति इति, पुनः सतः अभावः इति, अत्र सतः अभावः, अनन्तरं न विद्यते। सतः नाम यद् अस्ति इति, तस्य अभावः नास्ति इत्युक्ते अत्र यद् नास्ति तस्य भावः नास्ति इत्युक्ते यद् नास्ति तद् नास्ति एव इति। अनन्तरं पुनः सतः भावः न विद्यते, यद् अस्ति तस्य अभावः नास्ति इति। अनन्तरं तस्य भावः अस्ति, अतः यद् अस्ति तद् अस्ति एव। यद् नास्ति तद् नास्ति। अत्र यद् अस्ति तद् अस्ति, अत्र सरल अर्थः भवति तदेव। असत्, अत्र सत् इत्यनयोः उभयोः अपि अन्तः, तस्य अत्र तात्पर्यमिति। तत्त्वदर्शिनः जानन्ति इति अत्र अर्थं। यदि द्वयमपि तत्त्वदर्शिनः भवामः, अनयोः स्वरूपं तात्पर्यं पश्यामः चेत् तत्र वयमपि तत्त्वदर्शिनः भवामः इति अर्थः भवति। अत्र किमस्ति, अत्र असत्पदर्शः असत्पदार्थः कदापि न भवति। यथा शशशृङ्गादिः इति अत्र उदाहरणम् अस्ति। शशशृङ्गादिः इत्युक्ते शशस्य शृङ्गम् इति। शश इति जानाति किल, तस्य शृङ्गं भवति वा न। अत्र आकाशकुसुमम् इति वदति, आकाशस्य कुसुमम् अस्ति वा, पुष्पम् आकाशम् इति पुष्पम् अस्ति वा, न खलु। तदेव रीत्या तद्भवति इति। अत्र सत्पदार्थः सर्वदा भवति, यथा आत्मा। अनयोः उभयोः अपि सदसत्पदार्थयोः स्वरूपे निर्णयः केवलं तत्त्वज्ञानिनमेव भवति, न अन्येषाम् इति अत्र अर्थः। अत्र तद् आशाश्वतमस्ति इति किञ्चित् अपि वक्तुं शक्यते, एतदेव अस्ति अत्र। अस्तु। नासतो विद्यते भावः, नाभावो विद्यते सतः, उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः। सुमति वेङ्कटेशन् भगिनी। न असतः, न सतः, असतः, न असतः, न सतः, न भगिनी अहं यद् वदति तद् वदतु। न असतः। ओके भगिनि, सारी। न असतः, न असतः, विद्यते, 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 भावः, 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 न अभावः, न पावः, न पावः, अभावः। ओके, न अभावः, अत्र न इति अस्ति खलु, दीर्घ अस्ति खलु, न रस्व, न भा इत्युक्ते अभाव इति। न अभावः, न भावः, अत्र सन्धि अस्ति। ओके ओके भगिनि। न अभावः, न अभावः, वाह नास्ति, न अभावः। ओके ओके, न अभावः, न अभावः, विद्यते, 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 सतः, सदः, सदः, तकार सत, सतः, सतः, उभयोः, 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 अपि, अभि, अभि, अपि पकार प, अपि, अपि, दृष्टः, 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 अन्तः, अन्धः, अन्धः, तु, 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 अनयोः, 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 तत्त्वदर्शिभिः, तत्त्वदर्शिभिः, तत्त्वदर्शिभिः। नासतो विद्यते भावः,
नाशदो विद्यते भावः नाशदो चकार विद्यते चकार अत्र सरस्वती सा ओके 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 नासतो नाशतो चा नास्ति भगिनी सा नास नासा सता नास उक्तवती किल तदेव नासतो नासतो हा नासतो विद्यते भावः नासतो विद्यते भावः नाभावो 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 विद्यते सतः विद्यते सदः विद्यते सदः सत तकार सतः सतः उभयोरपि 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 हा उभयोरपि इत्युक्ते किम् उभयोरपि पि पकार ओके भाई उभयोरपि उभयोरपि दृष्टोन्तः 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 त्वनयोः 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 तत्त्वदर्शिभिः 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 नासतो विद्यते भावः नासतो विद्यते भावः नासतो विद्यते भावः नाभावो विद्यते सतः नाभावो विद्यते सतः नाभावो विद्यते सतः उभयोरपि दृष्टोन्तः उभयोरपि दृष्टोन्तः उभयोरपि दृष्टोन्तः त्वनयोस्तत्त्वदर्शिभिः त्वनयोस् त्वनयोस् तत्त्वदर्शिभिः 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 सम्यक् नासतो विद्यते भावः नाभावो विद्यते सतः नासतो विद्यते भावः नाभावो विद्यते सतः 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 नासतो विद्यते भावः नाभावो विद्यते सतः सतः उभयोरपि दृष्टोन्तः त्वनयोस्तत्त्वदर्शिभिः उभयोरपि दृष्टोन्तः स्तवनयोस्तत्त्वदर्शिभिः उभयोरपि दृष्टोन्तः स्तवनयोस्तत्त्वदर्शिभिः त्वनयोस्तत्त्वदर्शिभिः त्वदर्शि नास्ति तत्त्वदर्शी तत्त्वदर्शिभिः एवं त्वदर्शिभिः ओके त्वनयोस्तत्त्वदर्शिभिः त्वनयोस्तत्त्वदर्शिभिः फुल् श्लोक ओके नासदो विद्यते नासदो नास्ति नासतो नाशतो चा नास्ति सकार नाशतो नासतो विद्यते भावः ते नास्ति ते पूर्वे उक्तवती किल समान अक्षराणि खलु अत्र नाशतो नास्ति भगिनी सम्यक् वदतु नासतो ओके नाशतो विद्यते भावः
नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः सकार नास्ति अत्र ओन्ली तकार वकार अत्र स्क्रिप्ट् पश्यतु स्क्रीन् मध्ये किम् अस्ति पश्यतु तकार वकार एव अस्ति खलु त्वा स्त्वा सकार अस्ति वा न खलु स्वा नास्ति ओन्ली त्वा त्वनयोः ओके भगिनि स्तनयोः त्वा नास्ति भगिनि सकार नास्ति अत्र दृष्ट्वा वदतु तद् सकार वदति चेत् अत्र सकार अत्र गच्छति तः अत्र अस्ति किल विसर्गस्य सकार अत्र आसीत् अत्र इदानीं स्प्लिट् कृतवती खलु अतः तः अत्र विसर्ग भवति अनन्तरं केवल त वा एव अवशिष्यते अत्र अस्तु वा त्वनयोः भवति त्वनयोस्तत्त्वदर्शिभिः भवति ओके भगिनि स्तनयोस्तत्त्वदर्शिभिः अस्तु नाशतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः स्तनयोस्तत्त्वदर्शिभिः अहम् इदानीम् उक्तवती किल भगिनि स्त्वा नास्ति इति प्राक्टिस् करोतु अत्र सकार शकार पश्यतु किम् अस्ति शकार कथं लिखति सकार कथं लिखति इति पश्यतु अत्र सकार वा शकार वा वर्णमाला जानाति खलु अत्र पश्यतु एकवारम् अस्तु वा दृष्ट्वा अत्र लिखतु न शकार अस्ति वा सकार अस्ति वा अत्र शङ्कर शा वा सरस्वती सा वा ओके न अत्र लिखतु लिखति चेत् आगच्छति अस्तु वा क्लिष्टं नास्ति भगिनि सम्यक् अस्ति सर्वं सुलभम् अस्ति अस्तु वा किन्तु अत्र प्राक्टिस् आवश्यकं तदेव श्रीनिधि रेड्डी नास्तो विद्यते भावः नास्तो किम् अस्ति अत्र नास्तो अस्ति वा नासतो नासतो विद्यते भावः नाभावो विद्यते सतः अभयोरपि अस्ति वा पश्यतु आ वा उभयोरपि दृष्ट्वन्तः दृष्ट्वा नास्ति दृष्टो दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः नास्ति दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः प्राक्टिस् करोतु प्रीति श्रीराम भगिनी नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टन्तः त्वनयोस्तत्त्वदर्शिभिः दृष्टन्तः नास्ति दृष्टोऽन्तः नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः सम्पूर्णं वक्तव्यं त्वन्यो अस्ति वा न हलन्त अस्ति वा त्वनयोस्तत्त्वदर्शिभिः वेंकटेश्वरन वैदीश्वरन महोदय नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः सम्यक् एन् मंजुळा भगिनी नासतो विद्यते भावः
नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः। सम्यक्। विक्की महेन्द्र महोदय। नासतो विद्यते भाव भावः विसर्ग अस्ति। भावः एकवारं। नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः वदतु। त्वनयोस्तत्त्वदर्शिभिः। एकवारं। तत्त्वदर्शिभिः। इदानीं त्वनयोस्तत्त्वदर्शिभिः। सम्यक्। अरुणादया भगिनी। अरुणादया भगिनी। राम राम। नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः द्वा अस्ति वा? त्वनयोस्तत्त्वदर्शि त्वनयोस्तत्त्वदर्शिभिः। बि महाप्राण। त्वनयोस्तत्त्वदर्शिभिः नासतो विद्यते भावः न भावो विद्यते नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः। अनुराधा संपत् भगिनी। एकनिमिषम्। कट्। मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुख दुःखदाः आगमापायिनो नित्याः तांसि तिक्षस्व भारत। सम्यक्। विजया सुब्रह्मण्यन भगिनी। यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते। सम्यक्। पद्मारंगस्वामी भगिनी। नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः। हरिणी प्रिया शिवरामन भगिनी। मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः किमस्ति पश्यतु। शीतोष्णसुखदुःखदाः। एकनिमिषं। शु वा? शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तांस्ति तक्षस्व भारत। तांस्ति तिक्षस्व भारत। एवं। कमला मुतालिक देसाई भगिनी। यं हि नो व्यथयन्ते ते पुरुषं पुरुषश्रभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते। आनंदवल्ली भगिनी।
नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वन्यो अस्ति न सम्यक् वदतु त्वन्यो नकार हलन्त अस्ति वा हाफ् नास्ति वा त्वनयोस्तत्त्वदर्शिभिः नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः। अर्चना शशिकांत भगिनी। नासतो पश्यतु फस्ट् मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः धू अल्पप्राण एव घा महाप्राण शीतोष्णसुखदुःखदाः शीतोष्णसुख दुःख दुःख महाप्राण शीतोष्णसुख दुःखदाः आगमापायिनो नित्याः तान् अस्ति वा तान् न आगच्छति अत्र तां मकार तां स्थिति तां क्षिति क्ष्वस्व दृष्ट्वा वदतु तां स्थिति क्ष्व नास्ति क्षस्व तां स्थिति क्षस्व भारत। एवं प्राक्टिस् करोतु आगच्छति। रश्मिराव भगिनी। यं हि नव्यथयन्त्येते तं हि नव भगिनी कैन यू जस्ट यं हि नव्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोमृतत्वाय कल्पते। कविता के भगिनी। नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः। सम्यक् समापयामः। समयः जातः भगिनी। मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तां स्थितिक्षस्व भारत। यं हि नव्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोमृतत्वाय कल्पते। नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः। यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवा नीतिर्मतेर्मम। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी लोकोऽयं क्षोभरहितः ब्राह्मणाः सन्तु निर्भयाः। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीषाः
गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु। धन्यवादाः सर्वेभ्यः।